वो कैसे, जौहर क्या के पीछे। अभिवादये अहमस्मि गवीश द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य प्रभृति डिसेम्बर मासस्य 30 दिनाङ्कं यावत् राज्यत्रयस्य कुर्यात् यात्रां। गोवा कर्णाटक झारखण्डेषु अनेकेषु कार्यक्रमेषु भवेत् असौ सम्मिलिता। मुख्य सचिवानां पंचमस्य राष्ट्रीय सम्मेलनस्य अध्यक्षतां कुर्यात् प्रधानमंत्री नरेंद्र मोदी। दिनद्वयं यावत् प्रवर्तमाने सम्मेलने अनेकेषु प्रमुखविषयेषु भवेत् मन्थनम्। गहन पुनरीक्षणक्रमे तृणमूल कांग्रेस इत्येतस्य दलस्य मिथ्याचारः समक्षमायातः। सीएए इत्येतत् प्रमाणपत्रं प्रामाणिकं पत्रकत्वेन अङ्गीकृतं भवेत्। राज्ये अद्य प्रभृति एसआईआर इत्येतस्मिन् विषये भवेत् वादश्रवणम्। बांग्लादेशे अल्पसंख्यकेषु जायमानम् अत्याचारं विरुध्य समग्रे देशे क्रोधस्थितिः। दार्जिलिंग इत्यत्र भाजपा कार्यकर्तृभिः जनयात्रां कृत्वा कृतं विरोधप्रदर्शनम्। समग्रे उत्तरभारते शीतप्रकोपः अतिनीहारः च। राष्ट्रियराजधानीक्षेत्रस्य अनेकेषु स्थलेषु दर्शनक्षमता शून्यताङ्गता। न्यूनतमाधिकतमतापमानयोः अपचितिः। तृतीयायां 20-20 क्रिकेट स्पर्धायां भारतीय महिला दलस्य जयः। भारतीयदलेन 8 स्तोभहानिं कृत्वा श्रीलङ्कादलं पराजितम्। पञ्चस्पर्धासमन्वितायां श्रृङ्खलायां स्पर्धात्रयं विजित्य अग्रेसरं भारतीयं दलम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य प्रभृति डिसेम्बर मासस्य 30 दिनाङ्कं यावत् गोवा कर्णाटक झारखण्ड राज्यानां 4 दिवसीय यात्रायां भवेत्। अद्य सायं राष्ट्रपतिवर्या गोवा राज्यं प्राप्नुयात्। ततः च श्वः अर्थात् रविवासरे कर्णाटकराज्यस्य कारवारपत्तनात् जलगतपोतेन समुद्रयात्राम् असौ करिष्यति। अग्रिमदिने राष्ट्रपतिः जमशेदपुरनगरे ओल्चिकी इत्येतस्य शताब्दीसमारोहे सम्मिलिता भविष्यति। तस्मिन् एव दिने असौ जमशेदपुरस्थितस्य एनआईटी इत्याख्यस्य संस्थानस्य 15 दीक्षान्तसमारोहमपि सम्बोधयेत्। राष्ट्रपतिवर्या मंगलवासरे झारखण्डराज्यस्य गुमला इत्यत्र कार्तिकयात्रा इति नाम्ना आयोजिते अन्तर्राज्यीय जनसांस्कृतिकसमागमसमारोहे सम्बोधनं कुर्यात्। प्रधानमंत्री नरेंद्र मोदी नवदिल्ल्यां मुख्य सचिवानां पंचम राष्ट्रीय सम्मेलनस्य अध्यक्षतां कुर्यात्। सम्मेलनमिदं राष्ट्रीय विकास प्राथमिकतासु व्यवस्थितेन नैरन्तर्येण च संवादेन केन्द्र-राज्य सहभागितानां दृढीकरणदिशि महत्वपूर्णं कथ्यमानमस्ति। अस्य सम्मेलनस्य मुख्यः विषयः विकसितभारताय मानवपुञ्जी इति अस्ति। एतस्य अर्थः अस्ति यत् देशस्य जनसंख्या न केवलं संख्यारूपेण अपितु कुशलशक्तिरूपेण विकसिता भवेत्। एतदर्थं शिक्षां समीचीनतरां कर्तुं युवकेभ्यः कौशलप्रशिक्षणप्रदानार्थं भविष्ये वृत्त्यवसराणां सर्जनार्थं प्रशासनस्य बलं स्यात्। सम्मेलने 5 मुख्यक्षेत्रेषु विशेषावधानं प्रदास्यते। प्रारम्भिक बालशिक्षा, विद्यालयीयशिक्षा, कौशलविकासः, उच्चशिक्षा, क्रीडा, पाठ्येतरगतिविधयः, प्रविधेः उपयोगः, नियमेषु शिथिलता, कृष्यापूर्तिशृङ्खला, पर्यटनविकासः इत्येतादृशाः विषयाः चर्चायां सम्मिलिताः स्युः। मुख्यसचिवानां राष्ट्रीयसम्मेलनस्य आयोजनं 4 वर्षेभ्यः प्रतिवर्षं जायमानमस्ति। प्रथमं सम्मेलनं तावत् 2020-2000 जून मासे धर्मशालायाम् आयोजितमासीत् इति अवधानयोग्यम्। गतदिने वीरबालदिवसावसरे दिल्ल्याम् आयोजिते एकस्मिन् विशेषकार्यक्रमे प्रधानमंत्री नरेंद्र मोदी सहभागिताम् अकरोत्। 4 साहिबजादे इत्याख्यान् वीरपुत्रान् असौ अनमत्। सहैव गुजरीमातुः गुरुगोविन्दसिंहस्य 4 च वीरपुत्राणां वीरता देशस्य गौरवत्वेन
प्रधानमन्त्री ख्यापितवान्। असौ उक्तवान् यत् एतेषाम् आदर्शाः अधुनापि प्रत्येकं भारतवासिने शक्तिं प्रेरणां च प्रयच्छन्ति। एतस्मिन् कार्यक्रमे प्रधानमन्त्री राष्ट्रीय बाल पुरस्कारेण सम्मानिताः 20 संख्याकाः बालाः उपस्थिताः आसन्। अशेषे अपि देशे ह्यः वीरबालदिवसः आचरितः। अस्मिन् अवसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या ह्यः नवदिल्लीस्थिते विज्ञानभवने 18 संख्याकेभ्यः राज्येभ्यः केन्द्रशासितप्रदेशेभ्यश्च 20 बालेभ्यः प्रधानमन्त्री राष्ट्रीय बाल पुरस्कारान् प्रदत्तवती। सम्माननमिदं तेभ्यः बालेभ्यः प्रदत्तं गतं यैः कला, सेवा, खेल, वीरता, संस्कृति, पर्यावरण संरक्षण, विज्ञान प्रवृद्धि सदृशेषु क्षेत्रेषु असाधारणोपलब्धिः अर्जिता। प्रधानमंत्री राष्ट्रीय बाल पुरस्कारः भारत प्रशासनस्य एकं प्रतिष्ठित राष्ट्रीय सम्माननमस्ति यत् प्रत्येकस्मिन् वर्षे प्रतिभाशाली बालेभ्यः प्रोत्साहनरूपेण प्रदीयते। एतस्मिन् अवसरे राष्ट्रपतिवर्या तत्र उपस्थितबालानाम् उत्साहवर्धनं प्रेरणं च कृतवती। असौ तत्र कथितवती यत् ये विपरीतपरिस्थितिषु अपि साहसं दृढसङ्कल्पं दर्शयेयुः अथ च राष्ट्रनिर्माणे बालाः स्वभूमिकां निभालयेयुः इति। जिस देश के बच्चे देश प्रेम की भावना और ऊंचे आदर्श से भरे होते हैं उस देश की मानवता सुनिश्चित रहती है। प्रधानमंत्री राष्ट्रीय बाल पुरस्कार प्रदान करके आपको प्रोत्साहित किया गया है। इन पुरस्कार से देश के सभी बच्चों को प्रेरणा मिलेगी। मुझे विश्वास है कि आप जैसे वीर और प्रतिभाशाली बच्चे निरंतर अच्छा काम करते रहेंगे। ये तो शुरुआत है, जिंदगी बहुत उड़ान करने के लिए बाकी है। मुझे लगता है आपके प्रतिभा से भारत जरूर उत्साहित होगा और बहुत सारे बच्चे आपको फॉलो करेंगे। वो भी अपना अपना हुनर दिखाने के लिए वो भी प्रयास जरूर करेंगे। आप सभी बच्चों को एक बार फिर मैं बहुत बहुत बधाई देती हूँ और आपके उज्जवल भविष्य की कामना करती हूँ। केन्द्रीय गृह सहकारिता मंत्री अमित शाह वडोदरा इत्यत्र आयोजिते वैश्विक हिंदू वैष्णव प्रेरणा महोत्सवे दृश्यश्रव्य माध्यमेन संबोधनं कृतवान्। एषः महोत्सवः वल्लभ यूथ ऑर्गेनाइजेशन इत्याख्येन संघटनेन आयोजितम् आसीत्। भारतेन सह विश्वस्य 25 देशेभ्यः वैष्णवभक्ताः एतस्मिन् महोत्सवे सहभागं कृतवन्तः। अत्र पोथिजी इति ग्रन्थस्य पारायणं, श्रीमद्भागवत कथा, व्रज निदर्शनानि, व्यापारमेलकं, व्यावसायिकमेलनानि च सम्मिलितानि सन्ति। अयं हि महोत्सवः डिसेम्बर मासस्य 21 दिनाङ्के समारब्धमासीत्। वडोदरास्थिते च नवखली प्राङ्गणे एतत् सम्मेलनं प्रवर्तमानमस्ति। श्रीमद्भगवद्गीता भारतीय ज्ञान परंपरायाः विशिष्टः ग्रन्थः अस्ति। जीवन प्रबंधनपरः एषः ग्रन्थः बालेभ्यः अथ युवभ्यः अत्यन्तम् उपयोगी भवति। एतत् सर्वं विचार्य उत्तराखण्ड प्रशासनेन राज्ये विद्यालयस्तरे श्रीमद्भगवद्गीतायाः अध्ययनम् अनिवार्यं कृतमासीत्, यस्य च कार्यान्वयनम् अधुना विद्यालयेषु अवलोक्यमानमस्ति। अवलोकयन्तु एतत् सम्बद्धं वृत्तविशेषम्। उत्तराखंड राज्ये विद्यालय स्तरे श्रीमद्भगवद्गीतायाः अध्ययनम् अनिवार्यं यत् कृतं तस्य कार्यान्वयन रूपं प्रतिफलम् अवलोक्यमानमस्ति। विद्यालये प्रातःकालिकसभायां श्रीमद्भगवद्गीतायाः श्लोकानां पारायणं कुर्वत्यः छात्राः दृष्टिङ्गताः। सामूहिकपारायणस्य अनन्तरं तेषाम् अर्थादिकम् अथ जीवने तदुपयोगितां च छात्राभ्यः शिक्षिकाः बोधयन्ति। कुत्रचित् कर्मसन्देशः, क्वचित् च संयमात्मविश्वासादीनां शिक्षणं। छात्राः अपि अनेन उत्साहयुताः लाभान्विताः च सन्ति। भारतीयज्ञानपरम्परायाः महनीयग्रन्थस्य श्रीमद्भगवद्गीतायाः महिम्नः अथ उत्तराखण्डप्रशासनस्य सत्सङ्कल्पस्य वस्तुतः परिणामः एषः। हमारे स्कूल में रोज़ एक श्लोक पढ़ाया जाता है जो कि स्टूडेंट में उनकी लाइफ में एक बहुत ही एक मकसद के तहत लाया गया है। देहरादून नगरस्य राजपुर मार्गस्थितस्य राजकीय बालिका इंटर कॉलेज इत्याख्यस्य विद्यालयस्य अध्यापिकानां कथनमस्ति यत् श्रीमद्भगवद्गीता केनापि धर्मविशेषेण सम्बद्धः ग्रन्थः नास्ति। एषः ग्रन्थः जीवनप्रबन्धनार्थम्, अवसादनियन्त्रणार्थं च मुख्याधारभूतः अस्ति।
एतस्मिन् प्रतिस्पर्धान्विते युगे यदा छात्राः अवसादादिकम् अनुभवन्ति तदा श्रीमद्भगवद्गीतायाः उपदेशः अध्ययनं वा तेषां तासां च सहायकः सिद्धः स्यात्। सुबह प्रार्थना सभा में हम सभी बच्चे और हम सब लोग गीता के श्लोक गाते हैं और साथ ही उनको अर्थ भी समझाते हैं, तो उससे काफ़ी बच्चों को लाभ भी हुआ है। उनको आत्मनियंत्रण की भावना, अनुशासन उन्होंने सीखा है, जीवन में चुनौतियों का सामना कैसे किया जाए ये भी बच्चों को उससे सीखने को मिलता है, और जीवन जीने का तरीका। तो मुझे लगता है कि एक बहुत अच्छा प्रयास है। प्रशासनस्य एषः निर्णयः केवलं पाठ्यक्रमसम्बद्धः सामान्यादेशः नास्ति, अपि तु छात्राणां चरित्रनिर्माणक्रमे महत्त्वपूर्णः पदक्षेपः अस्ति। उत्तराखण्ड प्रशासनस्य एषः निर्णयः राजनीतिकैः सामाजिकैः चापि समर्थनम् आप्नुवन् अस्ति। उत्तराखण्ड राज्यस्य मन्त्री गणेश जोशी मुख्यमन्त्रिणः पुष्कर सिंह धामी वर्यस्य एतं निर्णयम् ऐतिहासिकं संसूचितवान्। निश्चितरूपेण परम्परा संवर्धनक्रमे एतादृशः पदक्षेपः स्तुत्यः श्लाघनीयः च। गवीशद् द्विवेदी, डीडी न्यूज़। विकसित भारतं जी रामजी इत्याख्यं विधेयकं केन्द्र प्रशासनस्य विकसित भारत एट 2047 इति दृष्ट्या संयुतमस्ति। अस्य उद्देश्यं ग्रामीणभारते वृत्तिम् उत्पादनं च स्थिरं कर्तुम् अवसंरचना निर्माणेन सह तस्याः संयोजनं च अस्ति। वर्षदशकद्वयपुरातनस्य मनरेगा इत्याख्य विधेयकस्य स्थले एतेन नूतनविधेयकेन न केवलं वृत्त्याः अवधिः वर्धिष्यते, अपि तु ग्रामीणानाम् आयः अपि अभिवृद्धिः करिष्यते। केन्द्रीय कृषिकल्याणमन्त्री शिवराज सिंह चौहानः डीडी न्यूज़ वाहिन्या सह विशिष्टवार्तावधौ एतत् संसूचितवान्। दिल्ली प्रशासनस्य पर्यावरण मंत्री मनजिंदर सिंह सिरसा दिल्ल्यां दुर्दिनं प्रदूषणस्थितिं च आलक्ष्य समाह्वानं प्रकाशितवान्। असौ उक्तवान् यत् पश्चिमीय विक्षोभेण दिल्ल्याः वातावरणं पुनः एकवारम् असमीचीनं भवितुं शक्नोति, अथ आगामिषु दिनेषु घननीहारः अपि अभिवृद्धः स्यात्। असौ नियमपालनाय जनान् प्रति आग्रहं कृतवान्। बांग्लादेशे अल्पसंख्यकेषु यः अत्याचारः जायमानः अस्ति तं विरुध्य समग्रे अपि देशे क्रोधस्थितिः अवलोक्यमाना अस्ति। दार्जिलिंग इत्यत्र भाजपा कार्यकर्तृभिः तत्र जनयात्रां कृत्वा विरोधप्रदर्शनं कृतम्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।